शैलवासिन्यै नमः ॐ गणेशजनन्यै नमः ॐ नवनीतप्रियायै नमः ॐ विश्वव्याप्तिन्यै नमः ॐ नैमिषारण्यवासिन्यै नमः ॐ अष्टमूर्त्यात्मिकायै नमः ॐ जातवेदस्वरूपिण्यै नमः ॐ कष्टदारिद्र्यशमन्यै नमः ॐ त्रैलोक्यमोहिन्यै नमः ॐ माङ्गल्यदायिन्यै नमः ॐ त्रैलोक्यजनन्यै नमः ॐ महेश्वर्यै नमः ॐ एकाक्षरायै नमः ॐ हेमवत्यै नमः ॐ प्राणशक्त्यै नमः ॐ पार्वत्यै नमः ॐ पापनाशिन्यै नमः ॐ एकमात्राय नमः ॐ अम्बिकायै नमः ॐ नारायणांशजाय नमः ॐ उग्रचण्डायै नमः ॐ गिराजतनुभवायै नमः ॐ दिद्र्यभेदिन्यै नमः ॐ उग्रवेगायै नमः ॐ जगन्मात्रे नमः ॐ गङ्गाधरकुटुम्बिन्यै नमः ॐ मञ्जुभाषिन्यै नमः ॐ पर्वतनन्दिन्यै नमः ॐ महाचिन्तनाशिन्यै नमः ॐ प्रत्यक्षब्रह्मरूपायै नमः ॐ ब्रह्मस्वरूपिण्यै नमः ॐ पूर्णब्रह्मस्वरूपिण्यै नमः ॐ बिन्दुनादस्वरूपिण्यै नमः ॐ प्रधानपुरुषाराध्यायै नमः ॐ नादरूपायै नमः ॐ ह्रीङ्कार्यै नमः ॐ प्रणवार्तस्वरूपिण्यै नमः ॐ त्रिपुरायै नमः ॐ शिवायै नमः ॐ सत्यधर्मरतायै नमः ॐ सर्वसाक्षिण्यै नमः ॐ सुशान्तरूपिण्यै नमः ॐ श्यामलायै नमः ॐ स्वधायै नमः ॐ सर्वस्तुत्तमोत्तमायै नमः ॐ शिवाभिय नमः ॐ श्रीविद्यायै नमः ॐ सात्रिगौर्यै नमः षोडशाक्षरदेवतायै नमः ॐ सत्त्वमयै नमः ॐ सौभाग्यदायै नमः ॐ सरस्वत्यै नमः ॐ सूक्ष्मायै नमः ॐ शीतांशुकृतशेख नमः ॐ सर्वकालसुमङ्गल्यै नमः ॐ सर्वभोगप्रदायै नमः ॐ सामशिखायै नमः ॐ श्रीचक्रवासिन्यै नमः ॐ शम्भव्यै नमः ॐ शङ्कर्यै नमः ॐ सर्वमङ्गलायै नमः ॐ संक्षोभनाशिन्यै नमः ॐ संसारार्णवतारिण्यै नमः ॐ क्षेमदायिन्यै नमः ॐ संसारबन्धकर्थे नमः ॐ संसारपर्यैवर्जितायै नमः ॐ फणीन्द्रभूषणायै नमः ॐ अमलायै नमः ॐ अमरसंसेव्याय नमः ॐ अन्नपूर्णायै नमः ॐ अमृतेश्वर्यै नमः ॐ अखिलागमसंस्तुतायै नमः ॐ अयोनिजायै नमः ॐ आपदातारिण्यै नमः ॐ आकाशरूपिण्यै नमः ॐ आद्यायै नमः ॐ आदित्यमण्डलगतायै नमः ॐ अनलप्रभवायै नमः ॐ कुमार्यै नमः ॐ कन्यकाय नमः ॐ कात्यायन्यै नमः ॐ कृपापूर्णायै नमः ॐ कल्याण्यै नमः ॐ कमलार्चितायै नमः ॐ कर्मब्रह्ममयै नमः ॐ कामकलनायै नमः ॐ काक्षितार्थप्रदायै नमः ॐ कमलस्थायै नमः ॐ कल्पवृक्षस्वरूपिण्यै नमः ॐ कुङ्कुमप्रीतायै नमः ॐ कुङ्कुमारुणरञ्जिताय नमः ॐ कौमोदक्यै नमः ॐ कुमुदिन्यै नमः ॐ कीर्त्यायै नमः ॐ कीर्तिप्रदायिन्यै नमः ॐ केशवप्रीतायै नमः ॐ किशोर्यै नमः ॐ क्लेशसङ्घनिवारिण्यै नमः ॐ क्रोधिन्यै नमः ॐ क्रोधनिलयायै नमः ॐ धर्मपत्न्यै नमः ॐ दयापराय नमः ॐ दीर्घमुख्यै नमः ॐ देव्यै नमः ॐ पुण्याय नमः ॐ पुत्रपौत्रवरप्रदायै नमः ॐ शैलपुत्रिकायै नमः